श्रीकुबेरस्तोत्रम्। कुबेरो धनद श्रीदः राजराजो धनेश्वरः। धनलक्ष्मी प्रियतमो धनाढ्यो धनिक प्रियः। दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः। दिव्यलक्षण संपन्नो दीनार्ति जनरक्षकः। धान्यलक्ष्मी समाराज्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिस् धर्म संरक्षणोत्सकः। निधीश्वरो निरालम्बो निधीनां परिपालकः। नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः। नवनागसमाराध्यो नवसंख्या प्रवर्तकः। मान्यश्चैत्ररथाधीशः महागुणगणान्वितः। याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः। राजचन्द्रो रमाधीशो रञ्जको राजपूजितः। विचित्रवस्त्रवेषाढ्य बृहद्गमनमानसः। विजयो विमलो वन्द्यो वन्दारुजनवत्सलः। विरूपाक्ष प्रियतमो विरागी विश्वतो मुखः। सर्वव्याप्तो सदानन्दः सर्वशक्ति समन्वितः। सामदानरतः सौम्यः सर्वबाधानिवारकः। सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः। सामदानप्रियः साक्षाद्विभव श्रीविराजितः। अश्ववाहन संप्रीतो अखिलाण्ड प्रवर्तकः। अव्ययोर्चन संप्रीतः अमृतास्वादन प्रियः। अलकापुर संवासी अहंकार विवर्जितः। उदार बुद्धिरुद्दाम वैभवो नरवाहनः। किन्नरेशो वैश्रवण कालचक्र प्रवर्तकः। अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रह। लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः। सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः। शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः। सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः। शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः। क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः। परोपकारी पापघ्नः तरुणादित्यसन्निभः। दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः। विश्वख्यातो वीतभय अनन्तानन्तसौख्यदः। प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने। तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम्। कुबेरो धनद श्रीदः राजराजो धनेश्वरः। धनलक्ष्मी प्रियतमो धनाढ्यो धनिक प्रियः। दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः। दिव्यलक्षण संपन्नो दीनार्ति जनरक्षकः। धान्यलक्ष्मी समाराज्यो धैर्यलक्ष्मी विराजितः। दयारूपो धर्मबुद्धिस्
धर्म संरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्या प्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्य बृहद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्ष प्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षाद्विभव श्रीविराजितः अश्ववाहन सम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चन सम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कार विवर्जितः उदार बुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवण कालचक्र प्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रह लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः शमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभय अनन्तानन्तसौख्यदः प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम् कुबेरो धनदश्रिदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्ति जनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मसंरक्षणोत्सुकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्या प्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्य बृहद्गमनमानसः
विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्ष प्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षाद्विभव श्रीविराजितः अश्ववाहन सम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोऽर्चन सम्प्रीतः अमृतास्वादन प्रियः अलकापुर संवासी अहंकार विवर्जितः उदार बुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवण कालचक्र प्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रह लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभय अनन्तानन्त सौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्र सन्निभम् कुबेरो धनदश्रिदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्ति जनरक्षकः धान्यलक्ष्मी समाराध्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्या प्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्य बृहद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्ष प्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षाद्विभव श्रीविराजितः अश्ववाहन सम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोऽर्चन सम्प्रीतः अमृतास्वादन प्रियः
अलकापुर संवासी अहंकार विवर्जितः उदार बुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवण कालचक्र प्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रह लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभय अनन्तानन्त सौख्यदः प्रातः काले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्र सन्निभम् कुबेरो धनदश्रिदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिक प्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षण संपन्नो दीनार्ति जनरक्षकः धान्यलक्ष्मी समाराज्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्म संरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्या प्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्य बृहद्गमनमानसः विजयो विमलो वन्द्यो वन्दारो जनवत्सलः विरूपाक्ष प्रियतमो विरागी विश्वतो मुखः सर्वव्याप्तो सदानन्दः सर्वशक्ति समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामदानप्रियः साक्षाद्विभव श्रीविराजितः अश्ववाहन संप्रीतो अखिलाण्ड प्रवर्तकः अव्ययोर्चन संप्रीतः अमृतास्वादन प्रियः अलकापुर संवासी अहंकार विवर्जितः उदार बुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवण कालचक्र प्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रह लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः
शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभय अनन्तानन्तसौख्यदः प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम्। कुबेरो धनदश्रिदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्ति जनरक्षकः धान्यलक्ष्मी समाराजो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिर्धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्या प्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्य बृहद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षाद् विभव श्रीविराजितः अश्ववाहन सम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चन सम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कार विवर्जितः उदारबुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवण कालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभय अनन्तानन्तसौख्यदः प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम्।
कुबेरो धनदश्रिदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षण संपन्नो दीनार्ति जनरक्षकः धान्यलक्ष्मी समाराज्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिस् धर्म संरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्या प्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्य वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्ष प्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्ति समन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षाद् विभव श्रीविराजितः अश्ववाहन संप्रीतो अखिलाण्ड प्रवर्तकः अव्ययोर्चन संप्रीतः अमृतास्वादन प्रियः अलकापुर संवासी अहंकार विवर्जितः उदार बुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवण कालचक्र प्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रह लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधन प्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्ध विग्रह सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभय अनन्तानन्त सौख्यदः प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्र सन्निभम् कुबेरो धनदश्रिदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षण संपन्नो दीनार्ति जनरक्षकः धान्यलक्ष्मी समाराज्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिस् धर्म संरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः
नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्या प्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्य वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतो मुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षाद्विभव श्रीविराजितः अश्ववाहन सम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चन सम्प्रीतः अमृतास्वादन प्रियः अलकापुरसंवासी अहंकार विवर्जितः उदार बुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवण कालचक्र प्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रह लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभय अनन्तानन्तसौख्यदः प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम् कुबेरो धनदश्रिदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्ति जनरक्षकः धान्यलक्ष्मी समाराज्यो धैर्यलक्ष्मी विराजितः दयारूपो धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्या प्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्य वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्षप्रियतमो विरागी विश्वतो मुखः
सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षाद् विभव श्रीविराजितः अश्ववाहन संप्रीतो अखिलांड प्रवर्तकः अव्ययोर्चन संप्रीतः अमृतास्वादन प्रियः अलकापुर संवासी अहंकार विवर्जितः उदार बुद्धिरुद्दाम वैभवो नरवाहनः किन्नरेशो वैश्रवण कालचक्र प्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रह लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शंकराराधन प्रियः शान्तः शुद्ध गुणोपेतः शाश्वतः शुद्ध विग्रह सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शंखहस्तधरः श्रीमान् परं ज्योतिः परात्परः क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः करुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभय अनन्तानन्त सौख्यदः प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्र सन्निभम् कुबेरो धनदश्रिदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षण संपन्नो दीनार्ति जनरक्षकः धान्यलक्ष्मी समाराजो धैर्यलक्ष्मी विराजितः दयारूपो धर्मबुद्धिस् धर्म संरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्या प्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्य वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्ष प्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षाद् विभव श्रीविराजितः अश्ववाहन संप्रीतो अखिलांड प्रवर्तकः अव्ययोर्चन संप्रीतः अमृतास्वादन प्रियः अलकापुर संवासी अहंकार विवर्जितः उदार बुद्धिरुद्दाम वैभवो नरवाहनः
किन्नरेशो वैश्रवणकालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः परोपकारी पापघ्नः तरुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभय अनन्तानन्तसौख्यदः प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम् कुबेरो धनदश्रिदः राजराजो धनेश्वरः धनलक्ष्मी प्रियतमो धनाढ्यो धनिकप्रियः दाक्षिण्यो धर्मनिरतः दयावन्तो दृढव्रतः दिव्यलक्षणसम्पन्नो दीनार्ति जनरक्षकः धान्यलक्ष्मी समाराजो धैर्यलक्ष्मी विराजितः दयारूपो धर्मसंरक्षणोत्सकः निधीश्वरो निरालम्बो निधीनां परिपालकः नियन्ता निर्गुणाकारः निष्कामो निरुपद्रवः नवनागसमाराध्यो नवसंख्या प्रवर्तकः मान्यश्चैत्ररथाधीशः महागुणगणान्वितः याज्ञिको यजनासक्तः यज्ञभुग्यज्ञरक्षकः राजचन्द्रो रमाधीशो रञ्जको राजपूजितः विचित्रवस्त्रवेषाढ्य वियद्गमनमानसः विजयो विमलो वन्द्यो वन्दारुजनवत्सलः विरूपाक्ष प्रियतमो विरागी विश्वतोमुखः सर्वव्याप्तो सदानन्दः सर्वशक्तिसमन्वितः सामदानरतः सौम्यः सर्वबाधानिवारकः सुप्रीतः सुलभः सोमो सर्वकार्यधुरन्धरः सामगानप्रियः साक्षाद्विभव श्रीविराजितः अश्ववाहन सम्प्रीतो अखिलाण्डप्रवर्तकः अव्ययोर्चन सम्प्रीतः अमृतास्वादनप्रियः अलकापुरसंवासी अहङ्कारविवर्जितः उदारबुद्धिरुद्दामवैभवो नरवाहनः किन्नरेशो वैश्रवणकालचक्रप्रवर्तकः अष्टलक्ष्म्या समायुक्तः अव्यक्तो मलविग्रहः लोकाराध्यो लोकपालो लोकवन्द्यो सुलक्षणः सुलभः सुभगः शुद्धो शङ्कराराधनप्रियः शान्तः शुद्धगुणोपेतः शाश्वतः शुद्धविग्रहः सर्वागमज्ञो सुमतिः सर्वदेवगणार्चकः शङ्खहस्तधरः श्रीमान् परं ज्योतिः परात्परः क्षमादिगुणसम्पन्नः शरण्यो दीनवत्सलः
परोपकारी पापघ्नः करुणादित्यसन्निभः दान्तः सर्वगुणोपेतः सुरेन्द्रसमवैभवः विश्वख्यातो वीतभय अनन्तानन्तसौख्यदः प्रातःकाले पठेत् स्तोत्रं शुचिर्भूत्वा दिने दिने तेन प्राप्नोति पुरुषः श्रियं देवेन्द्रसन्निभम्। इति श्री कुबेरस्तोत्रम्।